ंशम् सम्भाषणम् चित्ररचना भोः अहम् कृष्णफलके बहूनि चित्राणि लिखामि भवन्तः तत् दृष्ट्वा यत् इच्छन्ति तत् लिखन्तु श्रीमन् लेखन्या लिखामि उत अङ्कन्या केन लिखामः अङ्कन्या अपि

लिखतु यदि शक्नोति तर्हि वर्णमपि योजयत अंकन्या घटीम लिखामि राघवः किमपि न लिखति तूष्णीम उपविष्टवान् अस्ति सः किमर्थं राघव किमभवत अभवत् भवतः अहम् अङ्कनीं लेखनीं वा न आनीतवान् कथं लिखानी। మమీపే త్వ్యౌ స్వీకరు ధన్యవాదమన్ అంకన ఫలం వింశతి నిమశేషు భవంత చిత్రం రచయ్య దర్శయ పరస్పరం వార్తాం మాకు